ఇస్లాం బ్రదర్ పుష్పం చూసుకోవడం జరుగుతుంది. ప్రసన్నం కాజే ఉపశాంత తస్మై శ్రీ గురువే నమః. గురుర్బ్రహ్మా గురుర్విష్ణు గురుర్దేవో మహేశ్వర గురు సాక్షాత్ పరం తస్మై శ్రీ గురవే నమః. చూడామణి కృత విద్రుపద జీవితవాసి భవో విప్రముద్యాజ లీలా తాండవ ద్రవ్యారంభశ్చతుర్షశ్యాదథాకాశశరీరిణామవ్యాప్యవృత్తి క్షణికో విశేష గుణ ఇష్యతే. చతుర్షు నామ ఇదానీం ద్రవ్యాణాం సాధన్య నిరూపణ ప్రకరణమిదం. ద్రవ్యారంభ చతుర్షు స్యాత్ నామ చతుర్షు ద్రవ్యేషు నామ పృథివ్యప్తేజో వాయుషు చతుర్షు ద్రవ్యారంభకత్వం ద్రవ్య ఆరంభకత్వం నామ ద్రవ్య సమవాయి కారణత్వం ఇత్యర్థః. ద్రవ్యారంభకత్వం తస్య సాధన్యం ఇత్యుక్తం. తర్హి అంత్యావయవిని అవ్యాప్తి ద్రవ్యారంభకత్వం నామ కథం ఇత్యుక్తౌ కపాలాత్ కపాలస్య ఉత్పత్తి కపాలాత్ ఘటస్య ఉత్పత్తి ఇత్యేవం రూపేణ త్రిణుకాత్ చతురణుకస్య ఇత్యేవం రూపేణ తత్ర ద్రవ్యాణాం తత్ర ఏతేషాం చతుర్నామేవ ద్రవ్యారంభకత్వం అస్తి ఏతేషాం యతః సావయవత్వాత్. అన్యేషాం తావత్ విభుత్వం ఏవం అథవా అణుత్వం అస్తి. తథా ఆకాశ కాల ఆత్మ దిశాం తావత్ విభుత్వం నిరవయవత్వం తేషాం ఏక వ్యక్తిత్వం నిరవయవత్వం ఇత్యేవ వక్తవ్యం. ఏవమేవ మనః తావత్ అణు అతః తదపి నిరవయవం అతః సావయవాని ద్రవ్యాణి కాని ఇత్యుక్తో పృథివ్యం తేజో వాయవః ఏవ. అతః తేషాం చతుర్షు ద్రవ్యారంభకత్వం అస్తి. तर्हि पुनराशंकात्र भवेत् यत् अन्त्यावयवि यदस्ति अन्त्यावयवि नाम किं यदुत्तरं पुनः तस्य तदेव अवयवं यत्र न भवति केवलं अवयवित्वमेव तत्र अस्ति. यथा घटः अस्ति यथा वा इदानीं कपालः अस्ति चेत् कपालः अन्यस्य अवयवी भवति अन्यस्य अवयवः भवति. यथा कपालस्य कपालः अवयवी यतः कपालैः कपालः उत्पद्यते कपालाभ्यां च घटः उत्पद्यते. अतः कपालः कपालस्य अवयवी भवति. घटः यः अस्ति सः तं प्रति घट कपालः अवयवः भवति. अतः तत्र अवयवत्वम् अवयवित्वं द्वयमपि विद्यते किन्तु घटे तावत् अवयवित्वमेव. तर्हि तत्र किं जातं ततः किमपि नाम घटः अन्यस्मिन् अवयवः न भवति इत्यतः तत्र द्रव्यारम्भकत्वं न सम्भवति. तर्हि तादृशेषु घटादौ अन्त्यावयवेषु अव्याप्ते नाम द्रव्यारम्भकत्वं तत्र नास्ति. तर्हि कथं वा तत्र इदं साधर्म्यं घटते. अतः आशङ्का न च द्रव्यानारम्भके घटादाम् अव्याप्ति द्रव्य अनारम्भके घटादौ अव्याप्ति अन्त्यावयवे घटादौ अव्याप्ति इति चेत् अत एव उच्यते द्रव्य समवायिकारणवृत्ति द्रव्यत्व व्याप्य जातिमत्वस्य विवक्षितत्वात्. तथा च द्रव्य समवायिकारणवृत्तिः या द्रव्यत्व व्याप्या जातिः तादृश जातित्वम्. तथा च द्रव्य समवायकारणं नाम किं कपालादिकं तद्वृत्ति द्रव्यत्व व्याप्य जातिः पृथ्वीत्वादि जाति तत्त्वं तु पृथ्वीत्व जातिमत्वं तु घटादौ अपि अस्ति इत्यतः तत्र अव्याप्तिर् वार्यते इति. तदुत्तरम् अथाकाश शरीरिणां अथा तदुत्तरम् आकाश शरीरिणाम आकाशस्य शरीरी शरीरी नाम शरीरमस्य अस्ति इति शरीरी कस्य शरीरमस्ति इत्युक्ते आत्मनः. अतः शरीरी आकाश आत्मनाम अव्याप्य वृत्तिः क्षणिको विशेषगुणमुच्यते. अव्याप्य वृत्ति विशेषगुणवत्त्वं क्षणिक विशेषगुणवत्त्वं च तेषां साधनम्.
अव्याप्य वृत्ति क्षणिक विशेष गुणवत्व साधर्म्यमित्यर्थः। आकाशस्य विशेष गुणः शब्दः सच अव्याप्य वृत्ति। अव्याप्य वृत्तित्वं नाम किम्? अव्याप्य वृत्तित्वं नाम किम्? स्वप्रतियोगी स्वसामानाधिकरण्य उभय संबंधेन अभाव प्रतियोगित्वा सम्यक् वक्तव्यं। सामानाधिकरण्योभय सम्बन्धेन अभावः। नाम यत्रैव यत्र अधिकरणे प्रतियोगी एवम् अभावः उभयमपि विद्यते सः भवति। नाम यत्र शब्दः अस्ति कुत्र आकाशे अस्ति तत्रैव। नाम कश्चित् प्रदेशविशेषे शब्दः भवति अन्यत्र न भवति। तर्हि तत्र किं जातं? सः शब्दः आकाशे अव्याप्यवृत्तिः जायते भवति। तदुत्तरं यदा तदेव उच्यते, यदा किञ्चित् अवच्छेदेन शब्दः उत्पद्यते तदा अन्यावच्छेदेन तदभावस्यापि सत्त्वात्। तर्हि अव्याप्यवृत्तिविशेषगुणः शब्दः तत्त्वं आकाशे अस्ति एवं क्षणिकत्वञ्च अस्ति। क्षणिकत्वमपि तथैव विशेषगुणस्य अव्याप्यवृत्तित्वम् अव्याप्यवृत्तिः क्षणिकश्च यः विशेषगुणः शब्दः आकाशे। आत्मनि च कीदृशः भवति इत्युक्तौ ज्ञानादिकं तत् कथम् इत्यप्यग्रे उच्यते। क्षणिकत्वं नाम किम् इदानीं चेत् क्षणिकत्वञ्च तृतीयवृत्तित्वं सप्रतियोगित्वं नाम स्व उत्पत्तेः तृतीयक्षणे तस्य ध्वंसः जायते। नाम द्विक्षणावस्थायि यः भवति, द्विक्षणावस्थायी गुणः यः, सः क्षणिकः इति उच्यते। तथा च नाम क्षणद्वयमेव तिष्ठते इत्युक्तौ तृतीयक्षणे तस्य ध्वंसो भवति। अत एव उच्यते तृतीयक्षणवृत्तिः ध्वंसप्रतियोगित्वं। तृतीयक्षणवृत्तिः यः ध्वंसः शब्दः स्वोत्पत्तेः तृतीयक्षणे नश्यति। तर्हि तृतीयक्षणवृत्ते ध्वंसप्रतियोगित्वं शब्दे अस्ति एवमेव ज्ञानादीनाम् अस्ति। तत् कथमुच्यते तृतीयक्षणे तस्य नाशः भवति इति चेत् उच्यते अत्र कश्चन नियमः। योग्यविभुविशेषगुणानां स्वोत्तरवृत्ति विशेषगुण स्वोत्तरवृत्तिगुणनाश्यत्वात्। अत्र पश्यन्तु योग्य विभु विशेष गुणानाम् इति विभुद्रव्याणि कानि? विभुद्रव्याणि कानि भवन्ति? आकाशकालदिगात्मनः विभुद्रव्याणि तेषु विद्यमानाः विशेषगुणाः के? आदौ विशेषगुणाः के के भवन्ति? रूपं गन्धो रसस्पर्शः स्नेहः सांसिद्धिको द्रवः बुद्ध्यादिभावनान्तश्च शब्दवैशेषिका गुणः। तर्हि तेषु विभु विशेषगुणाः के? शब्दः बुद्ध्यादिभावना एवं शब्दः बुद्ध्यादिभावनान्ताः विभु विशेषगुणाः भवन्ति। एतावत्पर्यन्तम् आगतम्। एतेषु विभु विशेषगुणेषु योग्यः कः? योग्यः नाम किम्? इन्द्रियवेद्यः इति अर्थः। इन्द्रियवेद्यत्वं योग्यत्वं नाम इन्द्रियजन्यप्रत्यक्षविषयत्वम् इत्यर्थः योग्यत्वं नाम। तर्हि एतेषु विभु विशेषगुणेषु योग्यत्वं योग्याः विशेषगुणाः के? शब्दः मिलित्वापि वक्तुं शक्नुवन्ति, क्लेशः नास्ति। एकेन उच्यते इति कृत्वा अन्येन त्यक्तव्यम् इति वक्तुम् अस्ति। सुख दुःख ज्ञानं नास्ति वा? एवं बुद्ध्यादिभावनान्तः ज्ञानम् खलु? बुद्ध्यादिभावनान्तेषु कः योग्यः? बुद्धि सुख दुःख
इच्छा बुद्धि सुख दुख, इच्छा नास्ति इच्छा सुख। इंद्रिय देखो न विद्या वा, हाँ ज्ञायते वा, एवं एवं इंद्रिय विद्या। क्या इच्छा भवति चेत इच्छा भूत दुख, बुद्धि सुखा दुखा इच्छा। इच्छा द्वेष, हाँ प्रयत्न, प्रयत्न धर्म अधर्म, धर्मा धर्मो अभी धर्म ज्ञायते अधर्म, वा इंद्रियेण ज्ञायते वा। अन्यत् न जाने। किं किम् अवशिष्टम्? भावना, हाँ क्या संस्कार है? तद्य तदपि ज्ञायते वा इंद्रियेण। न ज्ञायते खलु। तर्हि ज्ञायते, धर्माधर्म संस्काराः न ज्ञायन्ते, ते योग्याः न भवन्ति। तर्हि इदानीं योग्य विभु विशेषगुणाः नाम के? बुद्धि सुख शब्द शब्द बुद्धि। सुख दुख, हाँ इच्छा द्वेष प्रयत्न, प्रयत्नाः। हाँ तर्हि एते गुणाः योग्य विभु विशेष गुणाः ज्ञातं वा? अवगतं वा? तर्हि एवं एतेषां एवं योग्य विभु विशेष गुणानां कः नियमः? स्वोत्तरवर्ति गुणनाश्यत्वात्। स्वोत्तरवर्ति इत्यस्य स्वाव्यवहित क्षणोत्तर उत्पन्न विशेष गुणनाश्यत्व नाम नैयायिकानां मते कथं भवति इत्युक्तौ, इदानीं प्रथमक्षणे ज्ञानम् उत्पन्नं चेत् द्वितीयक्षणे अन्यत् ज्ञानं वा भवतु इच्छा वा भवतु यत्किञ्चित् योग्यविशेष विभुविशेषगुणः यः उत्पद्यते तेन द्वितीयक्षणोत्पन्नेन योग्यविभुविशेषगुणेन प्रथमक्षणोत्पन्नस्य योग्यविभुविशेषगुणस्य नाशः तृतीयक्षणे भवति इति। तथा च प्रथमक्षणे एकं ज्ञानम् उत्पन्नम्, द्वितीयक्षणे न तृतीयम्। पुनः एकवारं तदेव चेत् गृहीतम्, प्रथमक्षणे एकं ज्ञानम् उत्पन्नम्, अथवा इदानीं शब्दं स्वीकुर्मः, शब्दस्थले इतोपि किञ्चित् स्फुटं ज्ञायते। इदानीं शब्दः दूरे कदाचित् दूरप्रदेशे कुत्रचित् उत्पन्नम्, इदानीम् इदं ज्ञायते खलु, यदा वृष्टिर्भवति तदा दूरे मेघगर्जनं श्रूयते, एवं खलु? तर्हि यदा तत्र मेघस्य नाम तत्र मेघगर्जनं जायते गर्जनं, तत् तस्मिन्नेव क्षणे भवता श्रूयते वा? अस्माभिः कदा श्रूयते? किञ्चित् विलम्बेन खलु श्रूयते, एवम् अनुभूयते वा न वा? सौण्ड् स्पीड् लैट् स्पीड् इति उच्यते। किं वेगः, एवं वेगः अधिकः सौण्ड् इत्यस्य वा लैट् इत्यस्य वा? लाइट इत्यस्य, लैट् इत्यस्य खलु। तर्हि आलोकस्य वेगः अधिकः शब्दापेक्षया इति। तर्हि द सौण्ड् हेस् टु ट्रावेल्, नाम यत्र शब्दः उत्पन्नः तस्मात् प्रदेशात् कर्णप्रदेशपर्यन्तं शब्दस्य तत्र किं प्रयाणम् अपेक्षते, नाम सौण्ड् हेस् टु ट्रावेल्। किन्तु तत्र यः शब्दः उत्पन्नः यस्मिन् क्षणे स एव शब्दः कर्णपर्यन्तम् आगच्छति वा इत्युक्तौ न। तत्र यः शब्दः उत्पन्नः तस्य द्वितीयक्षणे द्वितीयः शब्दः उत्पद्यते, तृतीयक्षणे अन्यः शब्दः उत्पद्यते, एवं रीत्या तत्र शब्दस्य धाराः भवन्ति, धारा भवति। तर्हि यः शब्दः कर्णे नाम कर्णषष्कुल्यवच्छिन्न आकाशे यावत् यः शब्दः आगच्छति सः शब्दः अस्माकं श्रोत्रेन्द्रियेण अस्माभिः श्रूयते। इदानीं प्रथमक्षणे एकः शब्दः उत्पन्नः, प्रथमशब्दः उत्पन्नः, द्वितीयक्षणे द्वितीयशब्दः उत्पन्नः,
तृतीय क्षणे इदानीं प्रथम शब्दस्य नाशः भवति केन द्वितीय क्षणोत्पन्न द्वितीय शब्देन तस्य प्रथम शब्दस्य नाशः कदा भवति तृतीय क्षणे भवति अवगतं वा स्वोत्तरवर्ति एवं पुनराश्यत्वं स्वशब्देन प्रथम शब्दः स्वीकर्तव्यः स्व उत्तरवर्ति इत्यस्य स्व स्व अव्यवहित क्षण उत्तर क्षणे उत्पन्नः यः द्वितीय शब्दः तेन द्वितीय शब्देन प्रथम शब्दस्य नाश्यत्वं स्व उत्तर क्षणवृत्ति गुणनाश्यत्वं तादृश गुणेन अस्य नाश्यत्वं भवति नाम अस्य नाशः भवति तर्हि प्रथमशब्दस्य नाशः कदा तृतीयक्षणे भवति तर्हि तादृशनाशप्रतियोगित्वं नाश्यत्वं नाम किं नाशप्रतियोगित्वं तथा च स्व अव्यवहित क्षणोत्तर उत्पन्न गुणजन्य नाशप्रतियोगित्वं कस्य योग्य विभु विशेष गुणानां अवगतम् तर्हि इदमुच्यते अत्र प्रथम शब्दस्य द्वितीय शब्देन नाशः तदेव उच्यते एवम् एवमेव रीत्या ज्ञानस्य विषये प्रथमक्षणे ज्ञानम् उत्पन्नं द्वितीयक्षणे इच्छा उत्पन्ना तर्हि इदं द्वयमपि योग्य विभु विशेषगुणाः एव खलु गुणे एव खलु गुणो एव खलु इमौ द्वौ ज्ञानमिच्छा द्वयोः अपि योग्य विभु विशेषगुणत्वम् अस्ति तर्हि प्रथम क्षणोत्पन्नस्य ज्ञानस्य द्वितीय क्षणोत्पन्नेन उत्पन्नया द्वितीय क्षणोत्पन्नया इच्छया नाशः भवति कदा तृतीय क्षणे तर्हि तृतीय क्षणे प्रथम क्षण उत्पन्न ज्ञानस्य नाशः भवति तर्हि ज्ञानं कियत् क्षणपर्यन्तं स्थितं क्षणद्वयमेव तस्य ज्ञानस्य अवस्थितिः तर्हि ज्ञानं क्षणिकम् ज्ञानं योग्य विभुविशेषगुणः तर्हि किं जातम् एवम् अव्याप्यवृत्तिः अपि ज्ञानम् अव्याप्यवृत्तिः इत्यस्य किमुक्तम् यस्मिन् अधिकरणे प्रतियोगी भवति तस्य अभावोऽपि तस्मिन्नेव अधिकरणे भवति चेत् सः अव्याप्यवृत्तिरित्युच्यते तर्हि ज्ञानं कुत्र उत्पद्यते शरीरावच्छेदेन आत्मनि उत्पद्यते तर्हि शरीरप्रदेशापेक्षया अन्यत्र आत्मा अस्ति वा न वा आत्मा विभुपदार्थः इति कृत्वा आत्मा सर्वत्र सर्वव्यापी तर्हि सर्वत्र अस्ति आत्मा तर्हि केवलं शरीराव एकावच्छेदेन आत्मनि ज्ञानमस्ति अपरावच्छेदेन आत्मनि ज्ञानं नास्ति इत्यतः ज्ञानम् अव्याप्यवृत्ति विशेषगुणः एवमेव सः क्षणिकः अपि क्षणिकं किमर्थम् इति चेत् इदानीं यथा उपपादितं यः नियमः उक्तः तेन तस्य क्षणिकत्वमपि सिद्धं तर्हि एवं ज्ञानादीनामपि इत्यनेन तदेव एवं ज्ञानादीनामपि ज्ञानादीनां ज्ञानादिकं यदा आत्मनि विभौ विभौ आत्मनि नाम सर्वमूर्तद्रव्योगसंयो सर्वमूर्तद्रव्यसंयोगिन्यात्मनि अथवा सर्वत्र व्यापिनि आत्मनि शरीराद्यवच्छेदेन उत्पद्यते शरीरावच्छेदेनैव ज्ञानम् उत्पद्यते किमर्थम् शरीरं शरीरस्य लक्षणं किमुक्तं दीपिकायां भोगायतनं शरीरं शरीरं नाम किं भोगायतनं भोगायतनम् इत्यस्य किम् इत्य अर्थः उक्तः तत्र सुखदुःखसाक्षात्कारः यदवच्छेदेनात्मनि सुखदुःखसाक्षात्कारः तद् भोगायतनम् तर्हि शरीरावच्छेदेनैव आत्मनि सुखदुःखसाक्षात्कार सुखदुःखसाक्षात्कारः इति उपलक्षणं ज्ञानमपि तत्रैव शरीरावच्छेदेनैव आत्मनि जायते तदेव अत्र उच्यते यदा आत्मनि विभौ शरीराद्यवच्छेदेनोत्पद्यते तदा घटाद्यवच्छेदेन तदभावः अस्ति एवं वा न वा तर्हि ज्ञानं किं जातम् इदानीं ज्ञानम् अव्याप्यवृत्तिगुणः जातः विशेषगुणः योग्यविभुविशेषगुणः एवं क्षणिकश्च एवं ज्ञानादिकम् अपि क्षणद्वयमा क्षणद्वयावस्था इत्थञ्च
अव्याप्य वृत्ति विशेष गुणवत्तम क्षणिक विशेष गुणवत्तम चार्थः। पृथिव्यादौ च रूपादिः यः विशेष गुणः अस्ति सः अस्ति इत्यतः अव्याप्य वृत्ति इति। यदि क्षणिक केवलं विशेष गुणवत्तम यदि साधर्म्यमुच्यते तदा पृथिव्यादौ अतिव्याप्ति। किमर्थं पृथिव्यादौ विशेष गुणः अस्ति? तर्हि रूपादि विशेष गुणः अस्ति इति कृत्वा पृथिव्यादौ अतिव्याप्ति, अतः अव्याप्य वृत्ति विशेष अव्याप्य वृत्तित्वम् इति उक्तम्। अव्याप्य वृत्ति विशेष रूपादिकं तु व्याप्य वृत्ति, पृथिव्यादौ अव्याप्य वृत्तिः संयो रूपादिकं यः विशेष गुणः सः तु अव्याप्य वृत्तिर्न व्याप्य वृत्तिः। तर्हि पुनः विशेष गुणत्वम् इति किमर्थम्? अव्याप्यवृत्तिविशेषगुणवत्त्वम् इत्युक्तं खलु। तत्र विशेषत्वं किमर्थं गुणे इति चेत्, पृथिव्यादौ यः संयोगः विशेष गुणः अस्ति सः अव्याप्यवृत्तिः गुणः, अतः अव्याप्यवृत्तिगुणवत्त्वं नाम अव्याप्यवृत्तिः यः गुणः संयोगः तद्वत्त्वं पृथिव्यामस्ति इत्यतः पृथिव्यादावतिव्याप्तिः, अतः विशेषत्वं विशेषगुणः संयोगः विशेषगुणः न भवति इत्यतः नातिव्याप्ति। पृथिव्यादाव अव्याप्यवृत्तिः संयोगादिरस्ति इत्यतः विशेषगुणेत्युक्तम्। न च रूपादीनामपि कदाचित् तृतीयक्षणे नाशसम्भवात् क्षणिकविशेषगुणवत्त्वम्। तर्हि रूपादिकं यत्र पृथिव्यादौ यत्र पृथिवीविशेषे रूपं पाकवशात् तृतीयक्षणे नष्टम्, तर्हि तत्र किं जातम्? क्षणिक विशेष गुणवत्वं तत्र आगच्छति। तर्हि क्षणिक विशेष गुणवत्वम् अस्ति इत्यतः क्षणिक क्षणिकत्वं क्षणिकत्व क्षणिक विशेष गुणवत्वम् अस्ति इत्यतः तर्हि तत्र अतिव्याप्तिः खलु। क्षणिकविशेषगुणवत्त्वम् इति इदं साधर्म्यं कुत्र अतिव्याप्तमिदानीं? यस्मिन् पृथिवी विशेषे तृतीयक्षणे पाकवशात् रूपं नष्टं, तादृशरूपं किं जातं? क्षणिकविशेषगुणः जातः। तर्हि क्षणिकविशेषगुणवत्त्वम् इदं तत्र पृथिवी विशेषे, सर्वत्र पृथिव्यां नास्ति, पृथिवी विशेषे इदानीम् अतिव्याप्तिः इति आशंका। न च रूपादीनामपि कदाचित् तृतीयक्षणे नाशसम्भवात् क्षणिकविशेषगुणवत्त्वं चित्त्यादातिव्याप्तमिति वाच्यं। तर्हि तदानीं तस्य अर्थः कः? क्षणिकविशेषगुणवत्त्वम् इत्यस्य अर्थः चतुःक्षणवृत्तिजन्यावृत्तिजातिमद्विशेषगुणवत्त्वस्य तदर्थत्वात्। चतुःक्षणवृत्ति यत् चतुःक्षणवृत्ति यज्जन्यं तादृशजन्य आवृत्तिः या जातिः तादृशजातिवत्त्वे सति विशेषगुणवत्त्वम्। इदानीम् अवगतं वा समासानां किमर्थं परिज्ञानमपेक्षते? इदानीं चतुःक्षणवृत्तित्वं जातौ वा जन्ये वा कुत्र अन्वेति? कस्य कुत्र तस्य विशेषणं विशेषणत्वम् इति कदा ज्ञायते? यदि तत्र कथं वा समासः सम्भवति इति ज्ञायते चेदेव। चतुःक्षणवृत्ति यज्जन्यम् इत्यपि वक्तुं शक्यते, चतुःक्षणवृत्तिः या जन्यावृत्तिजातिः इत्यपि वक्तुं शक्यते, किन्तु प्रकृते किम् अभिप्रेतं? चतुःक्षणवृत्ति यज्जन्यम्, अतः चतुःक्षणवृत्ति च जन्यं च चतुःक्षणवृत्तिजन्यम् इति वक्तुं। चतुःक्षणवृत्ति जन्यं यज्जन्यम्। इदानीं रूपादिकं तदवृत्तिः या जातिः इत्युक्तौ रूपत्वजातिर्भवति वा न भवति? क्षम्यतां, तदवृत्तिः या एव तादृशजातिमत्त्वे सति विशेषगुणवत्त्वम् इति किं चतुःक्षण तदेव उच्यते। एवं रीत्या क्षणिकविशेषगुणवत्त्वम् इत्यस्य परिष्कारः कृतः। अत्र चतुःक्षणवृत्ति इति किमर्थं निवेशितम् इति चेत्,
क्षणत्रयम् अपेक्षा बुद्धि क्षणत्रयम् तिष्ठति क्षण चतुष्टयम् तु न किमपि जन्यादिकम् तिष्ठति। इदानीम् अत्र ज्ञान विशेषः अपेक्षा बुद्धिर्नाम ज्ञायते, संख्यायाः उत्पत्तौ द्वित्वादि संख्यायाः उत्पत्तौ अपेक्षा बुद्धिर्भवति, तस्य च उत्पत्ति प्रकारः अपि पूर्वं बहुधा निरूपितः एव। नाम अयमेकः इत्यपेक्षा बुद्धिः, ततः द्वित्वत्व निर्विकल्पकं, तदुत्तरं द्वित्वत्व सविकल्पकं, तदुत्तरं द्वित्वस्योत्पत्तिः इति उच्यते। तर्हि तत्र अपेक्षा बुद्धेः क्षणत्रयं तत् तिष्ठति इत्यङ्गीक्रियते अपेक्षा बुद्धिः। नाम केवलं बुद्धिः नाम अपेक्षा बुद्धिर्नाम तदपि ज्ञानविशेषः एव। तर्हि ज्ञान सामान्यम् अपेक्षा बुद्ध्यपेक्षया अतिरिक्तं यत् ज्ञानादिकं सर्वं योग्यविशेषगुणाः ये विद्यन्ते ते सर्वेपि क्षणद्वयमेव तिष्ठन्ति, केवलम् अपेक्षा बुद्धिरेव क्षणत्रयं तिष्ठति इत्यङ्गीक्रियते। किमर्थं? तस्य संख्या द्वित्वादि संख्यायाः उत्पत्ति कारणत्वनिरूपणार्थम्। तर्हि क्षणचतुष्टयं तु अन्यत् किमपि नैव तिष्ठति, अतः चतुः क्षणवृत्ति यज्जन्यम् इत्युक्तौ अपेक्षा बुद्धेः ग्रहणं न सम्भवति, योग्यविभुविशेषगुणानां ग्रहणं न सम्भवति, अन्येषां विशेषगुणानां वा रूपादीनां स्वीक्रियताम्। तदवृत्तिः या जातिः तादृशजातिमत्वे सति जातिमान् यः विशेषगुणः, क्षम्यतां जातिमत्वे सति विशेषगुणवत्त्वमिति मया उक्तं तथा नास्ति, तादृशजन्यावृत्तिः जन्यावृत्तिजातिमान् यः विशेषगुणः इति वक्तव्यम्। जन्यावृत्तिजातिमान् यः विशेषगुणः, रूपादिगुणाः न भवन्ति विशेषगुणाः, किन्तु बुद्ध्यादिभावना बुद्ध्यादेः ये विशेषगुणाः ते एव भवन्ति। तद्वत्त्वे सति तद्वत्त्वं तादृशविशेषगुणवत्त्वम् इत्येव किं क्षणिकविशेषगुणवत्त्वम् इत्यस्य अर्थः। रूपत्वादिकं तु क्षणचतुष्टा चतुष्टय स्थायिन्यपि रूपादौ वर्तते इत्यतः चतुः क्षणवृत्तिजन्यावृत्तिजातिरित्यनेन रूपत्वादिजातेः ग्रहणं न सम्भवति, किन्तु बुद्धित्वादिजातीनामेव ग्रहणं। तादृशजातिमद्विशेषगुणत्वं तादृशजातिमान्यः विशेषगुणः बुद्ध्यादिगुणाः एव, तादृशविशेषगुणमित्वं यदस्ति तत् कुत्र अस्ति इत्युक्तौ केवलम् आत्म आकाशयोरेव, आकाशात्मनोरेव। इदानीम् ईश्वरज्ञानस्य चतुः क्षणवृत्तित्वात् ज्ञानत्वस्य तद्वृत्तित्वात् चतुक्षणवृत्तित्वात् ज्ञानत्वस्य तत् वृत्तित्वात् जन्ये इत्युक्तं चतुः क्षणवृत्ति यज्जन्यम् इति। किमर्थं? चतुः क्षणवृत्त्यवृत्तिः या जातिः इत्यपि सम्भवति खलु चेत्, ईश्वरज्ञानं यदस्ति तत् ईश्वरवत् नित्यं, तर्हि चतुः चतुक्षणावस्थायित्वम् ईश्वरज्ञानस्यापि सम्भवति, अतः तद्वारणार्थं चतुः क्षणवृत्ति यज्जन्यम् इत्युक्तम्। जन्यज्ञानं तु ईश्वरस्य नास्ति इत्यतः तस्य अतिव्याप्तिर्वारिते, यतः प्रकृते आकाशात्मनोः इत्युक्तम्, आत्मा तु द्विविधः भवति इत्यतः एवं रीत्या स्वीकर्तव्यम्। यदि तथा नास्ति आकाशजीवात्मनोरेव अत्र साधर्म्युच्यते, न तु आकाशात्मनोः इति ईश्वरस्यापि अत्र ग्रहणं नैव कर्तव्यमिति यदि चिन्त्यते तर्हि जन्यत्वम् इति न देयम्। चतुः क्षणवृत्त्यवृत्तिजातिमत् विशेषगुणवत्त्वम् इत्युक्तावपि तत्र सम्भवति। यद् आकाशजीवात्मनोः साधर्म्यं तदा जन्येति न देयम्। तर्हि तदानीं ज्ञानत्वादिकमादाय लक्षणसमन्वयस्तु न सम्भवति, यतः चतुः क्षणवृत्त्यवृत्तिः या जातिः इत्युक्तौ ज्ञानत्वजातिर्न भवति, यतः चतुः ईश्वरज्ञानस्य चतुक्षण चतुःक्षणवृत्तित्वात् इति चेत् चतुः क्षणवृत्त्यवृत्तिः या जातिः द्वेषत्वादिजातिः, ज्ञानत्वं मास्तु द्वेषत्वादिकमादाय तत्र नाम ज्ञानत्व अतिरिक्त ये योग्य विभु विशेष गुणवृत्ति जातिः अस्ति तादृशजातिमादाय तत्र समन्वयः सम्भवति, द्वेषत्वादिकमादाय लक्षणसमन्वयात्। परममहत्त्वस्य तादृशगुणत्वात् चतुर्थक्षणे द्वित्वादीनामपि नाशा अभ्युपगमात् द्वित्वादीनामपि तथात्वात् तद्वारणाय विशेषेति विशेषगुणत्वम् इति। किमर्थं? तदानीं नाम यद् आकाशजीवात्मनोरेव साधर्म्यं तर्हि विशेषत्वं किमर्थं निवेश्यते इत्यस्य
उच्यते परम महत्वम यदस्ति तद चतुःक्षण वृत्ति जन्या चतुःक्षण वृत्ति यवृत्ति जातिमान गुणः भवति एवमेव जुत्वादिकम् अपि तादृशमेव इत्यतः तद्वारणाय विशेषेति त्रिक्षण वृत्तित्वं वा वाच्यम् अथवा त्रिक्षण वृत्ति आवृत्ति त्रिक्षण वृत्ति जातिमत्वम् इत्यर्थः त्रिक्षण वृत्ति वृत्ति वृत्तौ विद्यमान जातिमत्व त्रिक्षण वृत्तित्वं वा तदर्थः नाम क्षणिकत्वम् इत्यस्य अर्थः द्वेषत्वादिकमादाय आत्मनि लक्षण समन्वयः तदपि पूर्ववदेव अत्रापि उच्यते इति अत्र बहु चिन्तनीयमस्ति नवचित्रं बहु कर्तव्यं भवति अतः नूतन अंशाः बहवः आगताः एवम् अत्र क्षणिकविशेषगुणवत्वम् इत्यस्यापि यत् परिष्कारादिकमुक्तं तदपि किञ्चित् सावधानतया चिन्तनं करणीयं तदानीमेव किञ्चित् अवगम्यते तर्हि अत्रैव स्थापयामि।